ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। देवी गायत्री छन्दप्राणायामि विनियोग ओं भूः। ममोपात्त समस्त दुर्दक्षे द्वारा श्री परमेश्वर प्रीत्यर्थम महेंद्र महर्षि गोत्राणां नवीन कुमार नामधेयस्य सुब्रह्मण्यन नामधेयस्य सह कुटुंबानां काश्यप गोत्राणां चैत्रा नामधेयस्य भारत नामधेयस्य सह कुटुंबानां वैनुल गोत्राणां ज्ञानशेखर नामधेयस्य एट्टपुरी नामधेयस्य वनिता नाम्याः दर्शित नामधेयस्य मनोहर नामधेयस्य उमा नाम्याः सह कुटुंबानां शिवगोत्राणां गिरिजा गुणशेखर नामधेयस्य प्रसाद नामधेयस्य गिरिजा नाम्याः प्रणया नामधेयस्य सह कुटुंबानां शिवगोत्राणां मनोहर नामधेयस्य निशांतिनी नाम्याः सह कुटुंबानां काश्यपगोत्राणां सुनील शेट्टे नामधेयस्य रमाकांत शेट्टे नामधेयस्य अमिता सुनील शेट्टे नामधेयस्य राज सुनील शेट्टे नामधेयस्य नेहा राज शेट्टे नामधेयस्य सह कुटुंबानां मकीर्य गोत्राणां उल्लासल नामधेयस्य कोमला नाम्याः दीना नाम्याः श्रीदेवी नामधेयस्य आकाश नामधेयस्य प्रवीण चंद्र नामधेयस्य नैनिका नाम्याः सह कुटुंबानां जनकुलगोत्राणां वीरांजनेयर नामधेयस्य श्री ललिता शिवज्योति नाम्याः साई कृष्ण नाम्याः प्रियंका नाम्याः SPVC Red Central Project व्यापारस्थलेषु सह कुटुंबानां दोहान गोत्राणां प्रवीण नामधेयस्य सह कुटुंबानां मुरली नामधेयस्य कांचना मुरली नाम्याः मेघा मुरली नामधेयस्य वर्षा मुरली नामधेयस्य लीला नाम्याः सह कुटुंबानां बसमती गोत्राणां पंडूरु अमर सिंह राजु नामधेयस्य चामर्ति नव्यता नाम्याः पंडूरु कौशित वर्मा नामधेयस्य पंडूरु रामराज नामधेयस्य पंडूरु कल्याणम्मा नामधेयस्य सह कुटुंबानां भारद्वाज गोत्राणां लीलावती नाम्याः किरण नामधेयस्य कात्यायिनी नाम्याः महिमा नाम्याः समृता नाम्याः हरीश नामधेयस्य रेखा नाम्याः इंद्राणी नाम्याः ममता नाम्याः सह कुटुंबानां तालकाल गोत्राणां अन्नम सुभाकर रेड्डी नामधेयस्य सौम्या श्रीनिधि श्रीनंदन नामधेयस्य उषा नाम्याः श्री वंशी नाम्याः दुर्गा नीरांज नामधेयस्य सह कुटुंबानां शिवगोत्राणां शिवरुद्रस्वामी नामधेयस्य बसवर राजेश्वरी नाम्याः चंदन आराध्य नामधेयस्य जयंत आराध्य नामधेयस्य सह कुटुंबानां नटपाल गोत्राणां गुणशेखर राजमाणिक्यं नामधेयस्य राजमाणिक्यं नामधेयस्य सह कुटुंबानां काश्यप गोत्राणां वर्षा उत्तम मक्वाना नामधेयस्य उत्तम नामधेयस्य शौर्य नाम्याः लक्ष्मण मक्वाना नामधेयस्य सह कुटुंबानां शिवगोत्राणां शिवरामकृष्ण नामधेयस्य कृष्णवेणी नाम्याः रम्या नामधेयस्य सह कुटुंबानां हरितगोत्राणां करूर चंद्रशेखर नामधेयस्य कोकुटा नाम्याः सह कुटुंबानां आत्रेयश गोत्राणां भारद्वाज नामधेयस्य हास्य बटुनी नाम्याः सह कुटुंबानां कृष्णत्र गोत्राणां अमिताभ समंता नामधेयस्य समंता नामधेयस्य सह कुटुंबानां श्रीवत्स गोत्राणां रामकृष्णन श्रीधर नामधेयस्य अखिलांडेश्वरी लता नाम्याः नारायणस्वामी विवेक नामधेयस्य जानकी श्वेता नाम्याः सह कुटुंबानां भारद्वाज गोत्राणां बालकृष्ण नामधेयस्य आदिका नाम्याः सह कुटुंबानां गुज्जल्ल गोत्राणां हेमलता दुरैस्वामी नामधेयस्य
यन्द्रजुलगोत्राणां साईकृष्णनामधेयस्य कुट्टिपट्टिनामधेयस्य सह कुटुम्बानां काश्यपगोत्राणां कौस्तवमातीनामधेयस्य स्वपन्कुमारमातीनामधेयस्य इन्द्रामातीनामधेयस्य सौरमातीनामधेयस्य वृषङ्कोमातीनामधेयस्य राम्यानीमातीनामधेयस्य सह कुटुम्बानां वीरबाशवगोत्राणां नागराज कुण्डलीनाम्याः पंपन्नानामधेयस्य शोभालकुण्डलीनामधेयस्य उमानाम्याः सहानाकुण्डलीनामधेयस्य सह कुटुम्बानां कुमारगोत्राणां विवेकानन्दन पळनियप्पन्नामधेयस्य मृगेश्वरीनाम्याः संजीवकुमारनामधेयस्य धन्यानाम्याः श्रीकार्तिकनामधेयस्य सह कुटुम्बानां पवनलगोत्राणां गोल्लिनेनी रमणराव नामधेयस्य हेमलतानाम्याः अनुषानाम्याः प्रेरणा-नामधेयस्य साई-कार्तिकेयनामधेयस्य नारायणराव नामधेयस्य सह कुटुम्बानां सुदर्शन-नामधेयस्य दाजी-नाम्याः जिञ्जोत्ति-नामधेयस्य सह कुटुम्बानां पुलिपालगोत्राणां हृदयसाई-नामधेयस्य चंद्रवती-नाम्याः सह कुटुम्बानां कौंडिन्यगोत्राणां लक्ष्मी-शिशिट्ला-नामधेयस्य अखिल-नामधेयस्य रेवती-नाम्याः गौतमसगोत्राणां सह कुटुम्बानां वामदेव-महर्षिगोत्राणां सुरेश-श्रीनिवासन-नामधेयस्य शोल कीर्तना-नामधेयस्य कुसुमा-नाम्याः अशोक-नामधेयस्य सह कुटुम्बानां शिवगोत्राणां सुन्दर-नामधेयस्य राधा-नाम्याः वैशाली-नाम्याः वैशाल-नामधेयस्य सह कुटुम्बानां शिवगोत्राणां कन्नन-नामधेयस्य सह कुटुम्बानां वसिष्ठगोत्राणां रिकी-नामधेयस्य महेन्द्र-नामधेयस्य सह कुटुम्बानां किन्नल्लगोत्राणां आद्य रघुशंकर-नामधेयस्य आरती-रघुशंकर-नामधेयस्य रुक्मिणी-सुकुमार-नामधेयस्य सह कुटुम्बानां शेट्टिनल्लगोत्राणां निखिली निरंजन-कुमार-नामधेयस्य शिवशंकर-राव-नामधेयस्य वेंकटेश्वर-राव-नामधेयस्य मोहनकृष्ण-नामधेयस्य कुमारकृष्ण मणिकण्ठन-नामधेयस्य विवेक-नामधेयस्य सह कुटुम्बानां विष्णुगोत्राणां जयसिंह-नामधेयस्य कोमला-नाम्याः हर्षिनी-नाम्याः सह कुटुम्बानां गौतमसगोत्राणां ओविया वेणुगोपाल राव-नामधेयस्य ओबुलिशेट्टी-नामधेयस्य सह कुटुम्बानां कौशिलगोत्राणां राजेश कुमार रोवर-नामधेयस्य विमल रोवर-नामधेयस्य वैभव रोवर-नामधेयस्य राधिका रोवर-नामधेयस्य सह कुटुम्बानां उल्लेश्वर-गोत्राणां मधुलता-नाम्याः सतीश कुमार-नामधेयस्य नाग-कार्तिक-श्रेया-नामधेयस्य सह कुटुम्बानां गंगाधर-गोत्राणां अक्षिता घंटे-गंपु-नामधेयस्य रेणुका घंटे-गंपु-नामधेयस्य सह कुटुम्बानां कौंडिन्यगोत्राणां अरविंद-कृष्ण-शर्मा-नामधेयस्य दीपिका-प्रसाद-नामधेयस्य अद्वैत-कृष्ण-नामधेयस्य CVSK शर्मा-नामधेयस्य लक्ष्मी-शर्मा-नामधेयस्य सह कुटुम्बानां मौद्गल-गोत्राणां दूपाटी-महेश-राम-नामधेयस्य उषाराणी-नाम्याः भारत-कुमार-नामधेयस्य सह कुटुम्बानां वनकुल-गोत्राणां गिरिजा-देवराजन-नामधेयस्य देवराजन-नामधेयस्य सह कुटुम्बानां काश्यपगोत्राणां पद्मिनी-मिश्रा-नामधेयस्य ऐश्वर्या-नाम्याः श्रीकण्ठ-नामधेयस्य सह कुटुम्बानां भारद्वाज-गोत्राणां श्रीगोपाल पेद्दिंटी-नामधेयस्य शेषा-सुनीता-नामधेयस्य सह कुटुम्बानां काश्यपगोत्राणां गणेशपाल-नामधेयस्य पाल-नामधेयस्य सह कुटुम्बानां इन्नल्लगोत्राणां आद्या-नामधेयस्य रघुशंकर-नामधेयस्य सह कुटुम्बानां पकदाल-गोत्राणां राजकुमार-नामधेयस्य नायडू-नामधेयस्य सह कुटुम्बानां काश्यपगोत्राणां मोहन कुमार
कुलंदरा नामधेयस्य राधिका नाम्याः शरण्या नाम्याः शंकर नामधेयस्य ईशान नामधेयस्य सह कुटुंबानां जिल्कार गोत्राणां अमृता नामधेयस्य तुलसीमाला नामधेयस्य श्रुति नामधेयस्य सह कुटुंबानां काश्यप गोत्राणां कुस्तव माजी नामधेयस्य स्वपन कुमार माजी नामधेयस्य इंद्रा माजी नामधेयस्य कस्तव माजी नामधेयस्य रम्यानी माजी नामधेयस्य विशांतराव माजी नामधेयस्य सौरव माजी नामधेयस्य सह कुटुंबानां भारद्वाज गोत्राणां नंदकुमार अयंगार नामधेयस्य अमिता नंदकुमार नामधेयस्य सह कुटुंबानां कांची गोत्राणां कैलाश नामधेयस्य बनवल्ला नामधेयस्य भागटी नामधेयस्य सह कुटुंबानां वशिष्ठ गोत्राणां वेंकटराव राज नामधेयस्य कनकदुर्गा नाम्याः महेंद्रवर्मा नामधेयस्य माधवी नाम्याः तुलसी नामधेयस्य कृष्ण किशोर नामधेयस्य सत्यवती नाम्याः सह कुटुंबानां वशिष्ठ गोत्राणां देवेंद्र मंगले नामधेयस्य एकनाथ नामधेयस्य देवती नाम्याः दामिनी नामधेयस्य सह कुटुंबानां सुलोचना आंटनी नामधेयस्य उमा महेश्वरी नाम्याः वैदेगी नामधेयस्य कौशल्या नाम्याः सह कुटुंबानां काश्यप गोत्राणां रेणुका नाम्याः वेंकटसाई नामधेयस्य जयकृष्ण तेजा नामधेयस्य मधुमानसा नामधेयस्य सह कुटुंबानां वशिष्ठ गोत्राणां विनय कुमार नामधेयस्य वेंकटरमणा भट्ट नामधेयस्य राजपाल गोत्राणां सुरेश रेड्डी नामधेयस्य वेंकटशरण्य नामधेयस्य निशांत नामधेयस्य अमृता नामधेयस्य समीरा नामधेयस्य सह कुटुंबानां याशिता गोत्राणां प्रतीक नामधेयस्य सोनम प्रिया नामधेयस्य प्रियंत नामधेयस्य अशोक श्रीवत्सव नामधेयस्य आशा श्रीवत्सव नामधेयस्य सह कुटुंबानां हरित गोत्राणां महादेवन नागसुब्रमण्य नामधेयस्य शोभा नागसुब्रमण्य नामधेयस्य अभिनव महादेव नामधेयस्य श्रीनीति नाम्याः सह कुटुंबानां कपिल गोत्राणां प्रियांशु नामधेयस्य महेश्वरी नाम्याः सह कुटुंबानां काश्यप गोत्राणां समीर नामधेयस्य सुकाराम सलूनके नामधेयस्य सागर तुकाराम सलूनके नामधेयस्य कमल तुकाराम सलूनके नामधेयस्य सह कुटुंबानां काश्यप गोत्राणां सुब्रह्मण्यम पिल्ली नामधेयस्य तुलसी पिल्ली नामधेयस्य स्वामी अर्चन पिल्ली नामधेयस्य श्रीबाल कुमारस्वामी पिल्ली नामधेयस्य स्वामी मंजुनाथ गणपति पिल्ली नामधेयस्य सह कुटुंबानां कौंडिन्य गोत्राणां नारायण नामधेयस्य मल्लिका नारायण नामधेयस्य विनोद नारायण नामधेयस्य प्रिया विनोद नामधेयस्य ऋषि विनोद नामधेयस्य ऋतु विनोद नामधेयस्य विजय नारायण नामधेयस्य इशिता विजय नामधेयस्य सान्वी विजय नामधेयस्य अनिता विजय नामधेयस्य सह कुटुंबानां शिवगोत्राणां वनराजन नामधेयस्य सेल्वी नाम्याः अंगालेश्वर नामधेयस्य रवींद्र कुमार नामधेयस्य सह कुटुंबानां काश्यप गोत्राणां प्रियंका श्रीवत्सव नामधेयस्य अजय श्रीवत्सव नामधेयस्य आयन श्रीवत्स नामधेयस्य सह कुटुंबानां श्रीवत्स गोत्राणां वेंकटरामन शर्मा नामधेयस्य पूर्ण चंद्र रामलक्ष्मी नाम्याः षण्मुख श्रीराम तरुण शर्मा नामधेयस्य लक्ष्मी श्रीनिवाड कार्तिक नामधेयस्य सह कुटुंबानां चंद्रल गोत्राणां कृष्णकुमारी विमलपल्ली नामधेयस्य रघु नामधेयस्य साई भार्गव नामधेयस्य गौतमी नाम्याः श्रवाणी नाम्याः अदय कुमार नामधेयस्य देवांश्री नामधेयस्य सह कुटुंबानां रेंटुपल्ल गोत्राणां शांताराम नामधेयस्य सौम्यश्री नाम्याः ऋषिता नाम्याः अक्षय नाम्याः सह कुटुंबानां इमल्ल गोत्राणां दोनवल्ली मोहन नामधेयस्य प्रमीला राणी नामधेयस्य
जाह्नवीनाम्याः गुण्डी विजयसाई वेङ्कटरत्नं नामधेयस्य ओशिनीनाम्याः चिरञ्जीवी नामधेयस्य सह कुटुम्बानां दिनकर ऐल् नामधेयस्य नीना ऐल् नामधेयस्य दीप्ति ऐल् नामधेयस्य कार्तिक ऐल् नामधेयस्य सह कुटुम्बानां शिवगोत्राणां पळनिस्वामी नामधेयस्य मालती नाम्याः शिवकुमार नामधेयस्य नीगा नामधेयस्य मन्विक् नामधेयस्य वेंकटेश कुमार नामधेयस्य सह कुटुम्बानां धनजय गोत्राणां उमा नाम्याः रामराज नामधेयस्य अजय सुहास नामधेयस्य अनुश्री नाम्याः नरेश नामधेयस्य सह कुटुम्बानां भारद्वाज गोत्राणां विजय सिंह नामधेयस्य सिंह नामधेयस्य सह कुटुम्बानां रुदिन्ल गोत्राणां प्रशांत नामधेयस्य कांता लक्ष्मम्मा नामधेयस्य रंजिता नाम्याः प्रेरणा नामधेयस्य प्रशांत नामधेयस्य सह कुटुम्बानां भारद्वाज गोत्राणां कार्तिक नामधेयस्य सह कुटुम्बानां नीलक शर्मा नामधेयस्य दिनेश शर्मा नामधेयस्य जिया शर्मा नामधेयस्य गयांश भारद्वाज नामधेयस्य संतोष नामधेयस्य सह कुटुम्बानां क्षेमस्थैर्य धैर्य वीर्य विजय भय आयुरारोग्य अष्टैश्वर्यानामभिवृद्ध्यर्थं धर्मार्थ काम्य मोक्ष चतुर्विधोपाय बलपुरुषार्थ सिद्ध्यर्थम इष्टकाम्यार्थ बलसिद्ध्यर्थम सत्संतान सौभाग्य शोभलावाप्त्यर्थम समस्ते मंगलावाप्त्यर्थम समस्त दुरितोपशान्त्यर्थम आरोग्य द्रहातर वज्र शरीर प्रसाद सिद्ध्यर्थम आदित्यादीनां नवानां ग्रहाणां शुभानुकूल्य प्रसाद बलसिद्ध्यर्थम कुटुम्बानां कुटुम्बस्य उचितकाले विवाह प्राप्त्यर्थम पुत्रसन्तति प्राप्त्यर्थम नूतन ग्रह प्रवेश प्राप्त्यर्थम पुत्र्याः पुत्रस्य अपार सरस्वती कटाक्ष विद्याहंस प्राप्त्यर्थम उद्योग प्राप्त्यर्थम राजद्वारे सर्वानुकूल्य प्रसाद सिद्ध्यर्थम सर्वाभीष्ट सिद्ध्यर्थम कुटुम्बानां कुटुम्बस्य व्यापारस्थलेषु लक्ष लक्ष कोटि कोटि लाभकर प्रसाद बल सिद्ध्यर्थम दृष्टिदोष भूमिदोष वास्तुदोष समस्त दृष्टिदोष पीठा परिहार संकट निवारण सिद्ध्यर्थम जातकरीतीनां नवग्रह दोष निवर्त्यर्थम नवग्रह देवतानुग्रह सिद्ध्यर्थम अष्टैश्वर्य महालक्ष्मी देवतानुग्रह सिद्ध्यर्थम कुलदेवता ग्रामदेवता इष्टदेवता त्रयस्त्रिंशत्कोटि देवतानुग्रह प्रसाद बल सिद्ध्यर्थम अस्य अखिलांडकोटि ब्रह्मांड नायकस्य अखिलाधारस्य अखिलवरेण्यस्य अखिलचरेण्यस्य स्वामिनः श्री महालक्ष्मी अंबिका समेत श्री महाविष्णुस्वामी परिपूर्ण अनुग्रह प्रसाद बल सिद्ध्यर्थम अरुणाचल क्षेत्रस्य श्री सुदर्शन देवता पूजाग्यम यंत्र पूजाग्यम सुदर्शन देवता होमाग्यम अभिषेक आराधन पूजाग्यम च अद्य करिष्ये अपवूपस्पृश्य